हरे कृष्ण। अथ तृतीयोऽध्यायः कर्मयोग। अर्जुन उवाच जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत् किं कर्मण घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चितं येन श्रेयोऽहमाप्नुयाम्। श्री भगवान उवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्राप्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगेन न कर्मणामनारम्भं नैष्कर्म्यं पुरुषाश्नुते न च सन्न्यासनादेवं सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातुतिष्ठत् कर्मकृत् कार्यते यवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यः आस्ते मनसा स्मरन् इन्द्रियार्थनिमूढात्मा मिथ्याचारस्य उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्मत्वं कर्मजायो कर्मणा शरीरे यात्रापि च तेन प्रसिद्धेन कर्मणा यज्ञार्थात् कर्मणो नेत्र लोकोऽयं कर्मबन्धनः तदेत कर्म कौन्तेय मुक्तसङ्गः समाचर स यज्ञः प्रजा सृष्टा पुरोवाच प्रजापति अनेन प्रसविष्यतं एष भस्विष्ठकामधु देवान् भावयतानेन ते देवा भावयन्तु वा परस्परं भावयन्तः श्रेयः परमवाप्स्यतः इष्टान् भोगान् वो देवा दास्यन्ते यज्ञभावितः तद्दत्तान् प्रदायैभ्यो यो भुङ्क्तेस्तेन एव स यज्ञशिष्टाशिनः सन्तो भुज्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवम् यत् कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरा समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अगायुरिन्द्रियारामो मोघं पार्थ स जीवस्ति यस्तात्मारतिरेव स्यात् आत्मयुक्तश्च मानवः आत्मन्नेव च सन्तुष्टः तस्य कार्यं विद्यते नैव तस्य कृतेनार्थो न कृतेन कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थाय पार्श्वः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिताय न कादय लोकसङ्ग्रहमेवापि सम्पश्य कर्तुमर्हसि यद्यदाचरति तत्तदेवेतरो जनः स्वयं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि न वर्तेयेन् जातु कर्मण्य तन्द्रिता मम वर्तमानुवर्तन्ते मनुष्यं पार्थ सर्वशः उत्सिदेयुरिमे लोका न कुर्यं कर्म चेदहं संकरस्य च कर्तस्यम् उपहन्यमिमप्रजम् सक्ता कर्मण्य विद्वांसो
यथा कुर्वन्ति भारत कुर्यात् विद्वान् तथा शक्तः चिकीर्षो लोकसंग्रहं न बुद्धिभेदं जनयेत् अज्ञानं कर्म संगीनं जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरः प्रकृति क्रियमाणानि गुणे कर्माणि सर्वशः अहंकारः मूढात्मा कर्ताहमिति मन्यते तत्तो इत्थु महाबाहो गुण कर्म विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णो विदो मन्दान् कृष्णविद्नो विचालयेत् नै सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसो निराशनिर्ममो भूत्वा युध्यस्व विगतज्वरम् येन मतमिदं नित्यम् अनुतिष्ठन्ति मे मानवः श्रद्धावन्तः सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये द्वैतदब्ध सूयन्तम् अनुतिष्ठन्ति मे मतः सर्वज्ञानविमूढाः विद्यनष्टानि चेतसः सदृशं चेष्टते स्वस्य प्रकृतिं ज्ञानवानपि प्रकृते यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छत् तौ यस्य परिपन्थिनौ श्रेयः स्वधर्मो विगुणो परधर्मात् अनुष्ठितः स्वधर्मो निधनं श्रेयः परधर्मो भयावः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नापि वार्ष्णेय बलादेव निरोचत श्रीभगवान् उवाच कामेश क्रोधेश रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनं इव वैरिणं धूमेन व्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणं कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानम् उच्यते एतद्विमोहयत्येष ज्ञानमावृत्तदेहम् तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजह्येन ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्याव इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मनः शत्रुं महाबाहो कामरूपं दुरासरम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्ण।